इयम आकाशवाणी संप्रति वार्ताः श्रूयन्ताम् प्रवाचकः रूपलाल शर्मा आदौ मुख्य वार्ताः प्रधानमंत्री श्री नरेन्द्र मोदी बाली मध्ये 17 G20 सम्मेलने भागग्रहणाय श्वः इण्डोनेशिया देशस्य त्रिदिवसीय यात्रायां गमिष्यति। हिमाचल प्रदेशे विधानसभा निर्वाचनस्य मतदान समाप्तेः अनन्तरं सर्वेषां दृष्टिः सम्प्रति गुजरात निर्वाचने वर्तते। तत्र विभिन्न दलानां राष्ट्रियाः राज्यस्तरीयाश्च नेतारः प्रचारं कुर्वन्ति। उपराष्ट्रपतिः जगदीप धनखड़ः उक्तवान् यत् आसियान संघटनं भारतस्य कृते अतीव महत्वपूर्णम् यतः एतत् क्षेत्रीय बहुपक्षीय वैश्विक व्यवस्थायाः कृते महत्वपूर्ण स्तम्भरूपेण वर्तते। पर्यावरण सचिवः लीना नन्दनः उक्तवती यत् विकास कार्येषु अनुकूलन स्थापनम् अस्माकं सर्वेषां दायित्वं वर्तते। अपि च क्रीडा वार्तासु अद्य 20 प्रतिविंशतिः विश्व चषक क्रिकेट प्रतिस्पर्धायाः अन्त्यचक्रे मेलबोर्न क्रिकेट क्रीडांगणे इंग्लैंड दलेन पाकिस्तान दलं 6 धावनांकैः 6 क्रीडकाणां च लाभ पुरस्सरं पराजितम्। अथ वार्ताः विस्तरेण प्रधानमंत्री श्री नरेन्द्र मोदी बाली मध्ये 17 G20 सम्मेलने भागग्रहणाय श्वः इण्डोनेशिया देशस्य त्रिदिवसीय यात्रायां गमिष्यति। सम्मेलनकाले G20 देशानां नेतारः सहैव वर्धमानः सशक्ताः भवेम इति सम्मेलन शीर्षकान्तर्गतं वैश्विक चिन्ता सम्बद्धेषु प्रमुखेषु विषयेषु सविस्तरं विचारयिष्यन्ति। G20 शिखर सम्मेलनस्य कार्यसूच्याः अनुसारं तत्र सम्मेल्य सत्रत्रयं भविष्यति। इमानि सत्राणि खाद्य ऊर्जा सुरक्षा स्वास्थ्य अन्तर्जालीय परिवर्तन विषयेषु भविष्यन्ति। सम्मेलनस्य समापन सत्रे इण्डोनेशियायाः राष्ट्रपतिः G20 इत्यस्य सम्मेलनस्य अध्यक्षतां सांकेतिक रूपेण प्रधानमन्त्रिणे श्री नरेन्द्र मोदिने समर्पयिष्यति। भारतदेशः औपचारिक रूपेण दिसंबर मासस्य प्रथम दिनांकात् 22 वर्षाच्च G20 इत्यस्य अध्यक्षतां निर्वक्ष्यति। यात्रावसरे प्रधानमन्त्री श्री नरेन्द्र मोदी समूह सम्बद्धानां देशानां कैश्चित् अन्यैः प्रधानमन्त्रिभिः सहापि द्विपक्षीयोपवेशनं करिष्यति। श्री नरेन्द्र मोदी बाली मध्ये स्थितं भारतीय जनसमुदायमपि सम्बोधयिष्यति अथ च सः भारतीय जनैः सह वार्तालापम् अपि विधास्यति। हिमाचल प्रदेशे विधानसभा निर्वाचनस्य अनन्तरं अधुना सर्वेषां दृष्टिः गुजरात निर्वाचने वर्तते। तत्र विभिन्न दलानां राष्ट्रिय राज्यस्तरीयाः नेतारः प्रचारं कुर्वन्ति। उपराष्ट्रपतिः जगदीप धनखड़ः उक्तवान् यत् आसियान संघटनं भारतस्य कृते अतीव महत्वपूर्णम् यतः एतत् संघटनं क्षेत्रीय बहुपक्षीय वैश्विक व्यवस्थायाः महत्वपूर्ण स्तम्भरूपेण वर्तते। अवधेयास्पदं वर्तते यत् ह्य कम्बोडिया देशस्य नोम पेन्ह नगरे 19वें आसियान भारत शिखर सम्मेलने उपराष्ट्रपतिः धनखड़ः अवदत् यत् भारत हिन्द प्रशांत क्षेत्रे आसियान संघटनस्य केन्द्रीय भूमिकायाः समर्थनं करोति। तेन इदमपि प्रोक्तं यत् क्षेत्रे शान्तिं समृद्धिं स्थिरतां च कर्तुं भारतस्य आसियान इत्यन्तर्गतं सम्मिलित देशानां दृष्टिः समानैव वर्तते। उपराष्ट्रपतिः उक्तवान् यत् भारतस्य दक्षिणपूर्व एशियायाः च प्राचीनकालादेव सांस्कृतिकः आर्थिकः सभ्यतागतश्च सम्बन्धः वर्तते।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। पर्यावरण सचिवः लीना नन्दनः उक्तवती यत् विकासकार्येषु अनुकूलनस्थापनम् आवश्यकं वर्तते। सा मिस्रदेशे जलवायु सम्मेलने COP27 इत्यस्मिन् भारतीय समूहस्य एकस्मिन् सत्रे अमूम् विषयं प्रत्यपादयत्। भारते अनुकूलनस्य सज्जतायाश्च दीर्घकालिक रणनीति विषये नन्दनमहोदयया अनुकूलनार्थं वित्तस्य आवश्यकता विषये अपि सबलं प्रोक्तम्। तया इदमपि प्रोक्तं यत् पारदर्शितायां निवेशकेषु च विश्वासस्य वर्धनाय वैश्विक आधारस्य निर्माणं अनुकूलन सज्जता च महत्वपूर्णा वर्तते। सुश्री नन्दनवर्या इदमपि अवोचत् यत् संस्थागत व्यवस्थायाः कार्ययोजनायाः निर्माणस्य संसाधनसंग्रहस्य च कार्यं युगवदेव अस्माभिः सर्वैरपि करणीयम्। अद्य 20-20 विश्व चषक क्रिकेट प्रतिस्पर्धायाः अन्तिम चक्रे मेलबोर्न क्रिकेट क्रीडांगणे इंग्लैंड दलेन पाकिस्तान दलं 6 धावनांकैः 6 क्रीडकाणां च लाभ पुरस्सरं पराजितम्। ध्यास्पदं वर्तते यत् पूर्वं क्रीडता पाकिस्तान दलेन 37-100 धावनांकाः समर्जिताः, परन्तु इंग्लैंड दलेन लक्ष्यमिदं अधिगतम्। इंग्लैंड दलस्य क्रीडकः सैम कर्णः स्पर्धा पुरुषः घोषितः। सेना प्रमुखः मनोज पांडे वर्यः द्विदिवसीय यात्रावसरे फ्रांस देशं प्रस्थितवान्। यात्राकाले सेना प्रमुखः द्वयोः देशयोर् मध्ये रक्षा सहयोगस्य वर्धनाय फ्रांस देशीयैः स्वसमकक्षैः वरिष्ठ सैन्य प्रमुखैः सह मेलनं विधास्यति। अथ च फावे पैवल इंडियन स्मृति स्थले माल्यार्पणमपि करिष्यति। इदं स्मृतिस्थलं तेषां 4 लक्षं भारतीय सैनिकानां स्मरणं कारयति ये प्रथम विश्वयुद्धे बलिदानं कृतवन्तः। श्री मनोज पांडे वर्यः भारत फ्रांस देशयोः रक्षा संबंध विषयेषु चर्चाम् अपि करिष्यति। ध्येयास्पदं वर्तते यत् अनया यात्रया द्वयोरपि देशयोः मध्ये विश्वास अवगमनादि विषयाणां दार्ढ्यं भविष्यति। रक्षामंत्री श्री राजनाथ सिंह राष्ट्रम् आश्वासितवान् यत् सशस्त्र बलानि भारते यदि कश्चित् आक्रांता कुदृष्टिं पातयिष्यति तर्हि अस्माकं सैन्य बलानि सबलं प्रत्युत्तरं प्रदास्यन्ति। रक्षामंत्री अद्य हरियाणा राज्यस्य झज्जर मध्ये एकं कार्यक्रमं संबोधयति स्म। सम्प्रति प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः सानिध्ये सर्वकारस्य मुख्यतया अवधानम् अस्मिन् विषये वर्तते यत् सैन्यदलानि भारतीय आभियान्त्रिक्या निर्मीयमाणैः अत्याधुनिकैः अस्त्रैः शस्त्रैः च सुसज्जितानि भवेयुः। अधुना मुख्य वार्ताः पुनरेकवारम्। प्रधानमन्त्री श्रीनरेन्द्रमोदी बाली मध्ये 17-G20 सम्मेलने भागग्रहणाय श्वः इण्डोनेशिया देशस्य 3-दिवसीय यात्रायां गमिष्यति। हिमाचल प्रदेशे विधानसभा निर्वाचनानन्तरं अधुना सर्वेषां दृष्टि गुजरात निर्वाचने वर्तते। उपराष्ट्रपतिः जगदीप धनखड़ः उक्तवान् यत् आसियान संघटनं भारतस्य कृते अतीव महत्वपूर्णम्। अपि च क्रीडावार्तासु अद्य 20-20 विश्व चषक क्रिकेट स्पर्धाया अन्तिम चक्रे मेलबोर्न क्रिकेट क्रीडांगणे इंग्लैंड दलेन पाकिस्तान दलं पराजितम् इति वार्ताः।